Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. Om. ॐ गणानां त्वां गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान शृण्वं नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसि न श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परम् मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना। भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्ष्यते चेदम् तथा श्रोष्यन्ति चापरे। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Mahabharat session. We are doing the first chapter in Adi Parva. And last week we have seen till 102 verses. So we continue from there. And just give me a moment. Yeah, that Brahmovacha, that 17 verse, we started and then we went till 102, 102.5. So now we have to start from Idam Dvaipayanaha Purva, 103. Idam Dvaipaya. Okay. Let's have that fix first. Ready, Anish? 103. Did you get that? Idam Dvaipayana Purva. Okay, let us. Idam Dvaipayana Purvam. Idam Dvaipayana Purvam Putramadhyapayachukam. Putramadhyapayachukam ततोऽन्येभ्योऽनुरूपेभ्यः ततोऽन्येभ्योऽनुरूपेभ्यः शिष्येभ्यः प्रददौ विभुः. शिष्येभ्यः प्रददौ विभुः. Arjun went with the opening prayers. Arjun, we'll come back to the tune. Okay, you can do it. So can I say it in the normal tune? Yes, please go ahead. Idam Dvaipayana Purvam Putramadhyapayachukam ततोऽन्येभ्योऽनुरूपेभ्यः शिष्येभ्यः प्रददौ विभुः. Perfect.
इदं द्वैपायनः पूर्वं पुत्रमध्यापयच्छुकम् ततोऽन्येभ्योऽनुरूपेभ्यः शिष्येभ्यः प्रददौ विभुः. I'm stuck in the opening prayer tune. Never mind. He first taught this epitome to his son Shuka, and then to others of his disciples who had the same qualifications. So we were seeing like how Ganeshji has agreed to do it. Then we saw what is in the content. Then all that description, and then what is happening is the description of Mahabharata is coming up. षष्टिं शतसहस्राणि sorry. Yeah, you can repeat, no problem. षष्टिंशतसहस्राणि चकाराण्याञ्च संहिताम् चकाराण्याञ्च संहिताम् त्रिंशच्छतसहस्रम् च त्रिंशच्छतसहस्रं च देवलोके प्रतिष्ठितम् देवलोके प्रतिष्ठितम् पित्रे पञ्चदश प्रोक्तम् पित्रे 15 प्रोक्तम् गन्धर्वेषु चतुर्दशः गन्धर्वेषु 14 एकंशतसहस्रम् तु एकंशतसहस्रं मानुषेषु प्रतिष्ठितम् मानुषेषु प्रतिष्ठितम् षष्टिंशतसहस्राणि चकाराण्यं संहिताम् त्रिंशच्छतसहस्रं च देवलोके प्रतिष्ठितम् पित्र्यै 15 प्रोक्तम् गन्धर्वेषु 14 एकंशतसहस्रं तु मानुषेषु प्रतिष्ठितम्. Very good. षष्टिंशतसहस्राणि चकाराण्याञ्च संहिताम् त्रिंशच्छतसहस्रम् च देवलोके प्रतिष्ठितम् पित्रे 15 प्रोक्तम् गन्धर्वेषु 14 एकंशतसहस्रम् तु मानुषेषु प्रतिष्ठितम्. He then completed another compilation consisting of 600,000 shlokas. Of these, 30,000 are known as the world of Devas. Then 1,500,000 in the world of Pitris, ancestors, Pitris. 1,400,000 in the world of Gandharvas and 100,000 in the world of mankind. Narado Shravayed Devan. नारदो श्रावयेद्देवान् असितो देवलः पितॄन् असितो देवलः पितॄन् गन्धर्वयक्षरक्षांसि श्रावयामास वैशुकः नारदो श्रावयद्देवान् असितो देवलः पितॄन् गन्धर्वयक्षरक्षांसि श्रावयामास वैशुकः. Very good. नारदो श्रावयेद् देवान् असितो देवलः पितॄन् गन्धर्वयक्षरक्षांसि श्रावयामास वैशुकः. Narada recited them to the Devas, Devala to Pitris, and Shuka to Gandharvas, Yakshas and Rakshasas. Asmimstu manushe loke. You can unmute yourself. अस्मिंस्तु मानुषे लोके वैशम्पायन उक्तवान् वैशम्पायन उक्तवान् शिष्यो व्यासस्य धर्मात्मा शिष्यो व्यासस्य धर्मात्मा
सर्ववेदविदां वरः सर्ववेदविदां वरः एकं शतसहस्रं तु एकं शतसहस्रं तु ए because it's a third line, correct. एकं शतसहस्रं तु एकं शतसहस्रं तु मयोक्तं वै निबोधत मयोक्तं वै निबोधत अस्मिंस्तु मानुषे लोके वैशम्पायन उक्तवान् शिष्यो व्यासस्य धर्मात्मा सर्ववेदविदां वरः एकं शतसहस्रं तु मयोक्तं वै निबोधत. Excellent. अस्मिंस्तु मानुषे लोके वैशम्पायन उक्तवान् शिष्यो व्यासस्य धर्मात्मा सर्ववेदविदां वरः एकं शतसहस्रं तु मयोक्तं वै निबोधत. One of the pupils of Vyasa, Vaishampayana, a man of just principles, the first amongst the learned in the Vedas, recited them in this world of mankind. No, I, Sauti, have also recited 100,000 verses of this great work. Duryodhano Manyumayo Mahadrumaha दुर्योधनो मन्युमयो महाद्रुमः Gandhः Karnः Shakunistasya Shakha स्कन्दः कर्णः शकुनिस्तस्य शाखा दुःशासनः फलपुष्पे समृद्धे दुःशासनः फलपुष्पे समृद्धे मूलं राजा धृतराष्ट्रो मनीषी मूलं राजा धृतराष्ट्रो मनीषी दुर्योधनो मन्युमयो महाद्रुमः स्कन्दः कर्णः शकुनिस्तस्य शाखा दुःशासनः फलपुष्पे समृद्धे मूलं राजा धृतराष्ट्रो मनीषी. Very good. दुर्योधनो मन्युमयो महाद्रुमः स्कन्धः कर्णः शकुनिस्तस्य शाखा दुःशासनः फलपुष्पे समृद्धे मूलं राजा धृतराष्ट्रो मनीषी. Duryodhana is like a great tree created out of anger. Karna is its trunk. Shakuni is its branches. Dushasana, its fruits and flowers. And weak Dhritarashtra is its root. Yudhishthiro dharmamayo mahadrumaha युधिष्ठिरो धर्ममयो महाद्रुमः Gandhorjuno भीमसेनोऽस्य शाखाः स्कन्धोऽर्जुनो भीमसेनोऽस्य शाखाः माद्रीसुतौ पुष्पफले समृद्धे माद्रीसुतो फलपुष्पे समृद्धे मूलं कृष्ण ब्रह्म च ब्राह्मणाश्च मूलं कृष्णो ब्रह्म च ब्राह्मणाश्च युधिष्ठिरो धर्ममयो महाद्रुमः One minute. Thiro, th महाप्राण. युधिष्ठिरो धर्ममयो महाद्रुमः स्कन्धोऽर्जुनो भीमसेनोऽस्य शाखाः माद्रीसुतौ पुष्पफले समृद्धे मूलं कृष्णो ब्रह्म च ब्राह्मणाश्च. Excellent. Yudhishthiro, excuse me. Yudhishthiro dharmamayo mahadrumaha स्कन्धोऽर्जुनो भीमसेनोऽस्य शाखाः माद्रीसुतौ पुष्पफले समृद्धे मूलं कृष्णो ब्रह्म च ब्राह्मणाश्च. Yudhishthira is a great tree created out of virtue and religion. Arjuna is its trunk. Bhima is its branches. Two sons of Madri are its flowers and fruits.
and Krishna, Brahma, and Brahmanas are its roots. Pandurjitva bahun deshan पाण्डुर्जित्वा बहून् देशान् बुद्ध्या विक्रमणेन च बुद्ध्या विक्रमणेन च अरण्ये मृगयाशीलः अरण्ये मृगयाशीलः न्यवसन्मुनिभिः सह न्यवसन्मुनिभिः सह पाण्डुर्जित्वा बहून् देशान् बुद्ध्या विक्रमणेन च अरण्ये मृगयाशीलः न्यवसन्मुनिभिः सह. Very good. पाण्डुर्जित्वा बहून् देशान् बुद्ध्या विक्रमणेन च अरण्ये मृगयाशीलः न्यवसन्मनुभिः सह. Pandu, after conquering many countries by his valor and wisdom, retired into a forest and took up his abode with the rishis. Mrugavyavaya nidhanat. One second. मृगव्यवाय निधनात् कृच्छ्रां प्राप सापदम् कृच्छ्रां प्राप स आपदम् जनप्रभृति पार्थानाम्. जन्म प्रभृति पार्थानाम्. What did I say? Janma prabhriti parthanam. जन्म प्रभृति पार्थानाम् तत्राचार विधिक्रमः तत्राचार विभिक्रमः मृगव्यवाय निधनात् कृच्छ्रां प्राप स आपदम् जन्म प्रभृति पार्थानाम् तत्राचार विधिक्रमः. Very good. मृगव्यवाय निधनात् कृच्छ्रां प्राप सापदम् जन्म प्रभृति पार्थानाम् तत्राचार विधिक्रमः. As a sportsman, he brought upon himself a very great misfortune by killing a stag when it was with its mate. Pandu's misfortune served as a warning for the conduct of all the princes of his house as long as they lived. Number 112. मात्रोरभ्युपपत्तिश्च मात्रोरभ्युपपत्तिश्च धर्मोपनिषदं प्रति धर्मोपनिषदं प्रति धर्मस्य वायोः शक्रस्य धर्मस्य वायोः शक्रस्य देवयोश्च तथाश्विनोः देवयोश्च तथाश्विनोः मात्रोरभ्युपपत्तिश्च धर्मोपनिषदं प्रति धर्मस्य वायोः शक्रस्य देवयोश्च तथाश्विनोः. Good. मात्रोरभ्युपपत्तिश्च धर्मोपनिषदं प्रति धर्मस्य वायोः शक्रस्य देवयोश्च तथाश्विनोः. His two wives, Kunti and Madri, according to the ordinance of the Shastras, admitted to the embraces the celestials, Dharma, Vayu, Shakra, and two Ashwins, so that the race of Pandu might not be extinct. Last two for you. Then Anika and Arjuna are going to chant, right? No, they are in a class. Okay, so only you. Yeah. Okay, so we'll do two more for you. Two together. तापसैः सह संवृद्धाः तापसैः सह संवृद्धाः मातृभ्यां परिरक्षिताः मातृभ्यां परिरक्षिताः मेघ्यारण्येषु पुण्येषु मेघ्यारण्येषु पुण्येषु महतामाश्रमेषु च महतामाश्रमेषु च ऋषिभिर्यत्तदानीता ऋषभिर्यत्तदानीता धार्तराष्ट्रान् प्रति स्वयम् धातराष्ट्रान् प्रति स्वयम्
शिशवश्चाभिरूपाश्च शिशवश्चाभिरूपाश्च जटिला ब्रह्मचारिणः जटिला ब्रह्मचारिणः तापसैः सह संवृद्धाः मातृभ्यः परिरक्षिताः मेघारण्येषु पुण्येषु महतामाश्रमेषु च ऋषिभिर्यत्तदा नीता धातराष्ट्रान् प्रति स्वयं शिवश्चाभिरूपाश्च शिशव शिशवश्चाभिरूपाश्च जटिला ब्रह्मचारिणः. Well done. Thank you, my dear. तापसैः सह संवृद्धाः मातृभ्यां परिरक्षिताः मेघ्यारण्येषु पुण्येषु महतामाश्रमेषु च ऋषिभिर्यत्तदा नीता धार्तराष्ट्रान् प्रति स्वयं शिशवश्चाभिरूपाश्च जटिला ब्रह्मचारिणः. When these offsprings of the celestials were grown up under the care of their two mothers, and in the society of holy rishis, in the midst of great groves, and in the holy hermitage, they were taken by the rishis into the presence of Dhritarashtra and his sons. They followed them in the garb of brahmacharis, and as students, their hairs were tied in knots on their heads. Now, adults can volunteer. Lataji. 115. पुत्राश्च भ्रातरश्चेमे पुत्राश्च भ्रातरश्चेमे शिष्याश्च सुहृदश्च वः शिष्याश्च सुहृदश्च वः पाण्डवा एत इत्युक्त्वा पाण्डवायेत इत्युक्त्वा मुनयोऽन्तर्हितास्ततः मुनयोऽन्तर्हितास्ततः पुत्राश्च भ्रातरश्चेमे शिष्याश्च सुहृदश्च वः पाण्डवायेत इत्युक्त्वा मुनयोऽन्तर्हितास्ततः पुत्राश्च भ्रातरश्चेमे शिष्याश्च सुहृदश्च वः पाण्डवा एत इत्युक्त्वा मुनयोऽन्तर्हितास्ततः. Are these pupils, said they, are your sons, your brothers, and your friends. They are the Pandavas. So saying, they went away. तांस्तैर्निर्वेदितान् दृष्ट्वा तांस्तैर्निर्वेदितान् दृष्ट्वा पाण्डवान् कौरवास्तदा शिष्टाश्च वर्णाः पौराये ते हर्षाच्चुक्रुशुर्भृशम् तांस्तैर्निवेदितान् दृष्ट्वा पाण्डवान् कौरवास्तदा शिष्टाश्च वर्णाः पौराये ते हर्षाच्चुक्रुशुर्भृशम्. तांस्तैर्निवेदितान् दृष्ट्वा पाण्डवान् कौरवास्तदा शिष्टाश्च वर्णाः पौराये ते हर्षाच्चुक्रुशुर्भृशम्. When the Kuru people saw that they were introduced by rishis as the sons of Pandu, the higher class amongst them loudly shouted with joy, Ahuh ke chinnatasyaiते आहुः के छिन्नतस्तस्यैते तस्यैत इति चापरे तस्यैत इति चापरे यदा चिरमृतः पाण्डुः कथं तस्येति चापरे
आहुः केचिन्न तस्यैत इति चापरे यदा चिरमृतः पाण्डुः कथं तस्येति चापरे बहु केचिन्न तस्यैत इति चापरे यदा चिरमृतः पाण्डुः कथं तस्येति चापरे. Some, however, said they were not the sons of Pandus. Others said they were. Some said how they could be the sons of Pandu, who was dead long ago. Swagatam sarvatha dishtya. स्वागतं सर्वथा दिष्ट्या पाण्डोः पश्याम सन्ततिम्. पाण्डोः पश्याम सन्ततिम् उच्यतां स्वागतमिति उच्यतां स्वागतमिति वाचो श्रूयन्त सर्वशः. वाचो श्रूयन्त सर्वशः स्वागतं सर्वथा दिष्ट्या स्वागतं सर्वथा दिष्ट्या पाण्डोः पश्याम सन्ततिम् उच्यतां स्वागतमिति वाचो श्रूयन्त सर्वशः. Correct. स्वागतं सर्वथा दिष्ट्या पाण्डोः पश्याम सन्ततिम् उच्यतां स्वागतमिति वाचो श्रूयन्त सर्वशः. Voices, however, were heard from all sides crying, "They are welcome. Through divine providence, we see before us the sons of Pandu. Let their welcome be proclaimed." तस्मिन्नु परते शब्दे तस्मिन्नु परते शब्दे दिशः सर्वाणि नादयन् दिशः सर्वाणि नादयन् अन्तर्हितानां भूतानां निस्वनस्तुमुलोऽभवत् निस्वनस्तुमुलोऽभवत् पुष्पवृष्टिशुभागन्धाः पुष्पवृष्टिशुभा गन्धाः शङ्खदुन्दुभिनिस्वनाः शङ्खदुन्दुभिनिस्वनाः आसन् प्रदेशे पार्थानाम् आसन् प्रदेशे पार्थानाम् तदद्भुतमिवाभवत् तदद्भुतमिवाभवत् तस्मिन्नु परते शब्दे दिशः सर्वाणि नादयन् अन्तर्हितानां भूतानां निस्वनस्तुमुलोऽभवत् पुष्पवृष्टिशुभा गन्धाः शङ्खदुन्दुभिनिस्वनाः आसन् प्रदेशे पार्थानां तदद्भुतमिवाम्भवत् तदद्भुतमिवाभवत् तस्मिन्नु परते शब्दे दिशः सर्वाणि नादयन् अन्तर्हितानां भूतानां निस्वनस्तुमुलोऽभवत् पुष्पवृष्टिशुभा गन्धाः शङ्खदुन्दुभिनिस्वनाः आसन् प्रदेशे पार्थानां तदद्भुतमिवाभवत्. When the acclamations of the people ceased, tremendous plaudits of invisible spirits were heard, echoing every point of the heavens. Showers of fragrant flowers fell, and conches and kettle drums were sounded. Such wonders happened when the princes arrived. तत्प्रीत्या चैव सर्वेषाम् पौराणां हर्षसम्भवः शब्द आसीन् महांस्तत्र दिवस्पृक्कीर्तिवर्धनः
तत्प्रीत्या चैव सर्वेषां पौराणां हर्षसम्भवः शब्द आसीन्महांस्तत्र दिवस्पृक्कीर्तिवर्धनः Good. तत्प्रीत्या चैव सर्वेषां पौराणां हर्षसम्भवः शब्दासीन्महंस्तत्र दिवस्पृक्कीर्तिवर्धनः. The joyous cry of the citizens in expression of their pleasure for the happy event was so great that it reached the very heavens. Te dhite nikhilan vedan. Is it Vedan? Vedan. ते धीत्य निखिलान् वेदान् शास्त्राणि विविधानि च. Is it Shastrani? Yes. Yes. Sandhi is broken, so cha Yeah, has yeah. become शास्त्राणि विविधानि च व्यवसन् पाण्डवास्तत्र पूजिता अकुतो भयाः. न्यवसन् पाण्डवास्तत्र पूजिता अकुतो भयाः ते धीत्य निखिलान् वेदान् शास्त्राणि विविधानि च न्यवसन् पाण्डवास्तत्र पूजिता अकुतो भयाः विधीत्य निखिलान् वेदान् शास्त्राणि विविधानि च न्यवसन् पाण्डवास्तत्र पूजिता अकुतो भयाः. Without any apprehension from anyone and much respected by all the people, the Pandavas lived there, having studied the whole of the Vedas and various other Shastras. Yudhishthirasya shauchena युधिष्ठिरस्य शौचेन प्रीताः प्रकृतयो भवन्. प्रीताः प्रकृतयो भवन् धृत्या च भीमसेनस्य धृत्या च भीमसेनस्य विक्रमेणार्जुनस्य च विक्रमेणार्जुनस्य च युधिष्ठिरस्य शौचेन प्रीताः प्रकृतयो भवन् धृत्या च भीमसेनस्य विक्रमेणार्जुनस्य च Very good. Thank you, Lataji. युधिष्ठिरस्य शौचेन प्रीताः प्रकृतयो भवन् धृत्या च भीमसेनस्य विक्रमेणार्जुनस्य च. The chief men of the city were highly pleased with the purity of Yudhishthira, the strength of Bhima, and the gallantry of Arjuna. Radha Krishnan ji. 1, 2, 4. Guru Shushrushaya Kshantia गुरुशुश्रूषया क्षान्त्या Yamayorvinayena च यमयोर्विनयेन च तुतोषलोकः सकलः तुतोषलोकः सकलः तेषां शौर्यगुणेन च. तेषां शौर्यगुणेन च गुरुशुश्रूषया क्षान्त्या यमयोर्विनयेन च तुतोषलोकः सकलः तेषां शौर्यगुणेन च. Very good. Guru Shushrushaya Kshantya Yamayorvinayena च तुतोषलोकः सकलः तेषां शौर्यगुणेन च. The obedience to all the superiors, patience and the humility of Nakula and Sahadeva, all people were rejoiced to see their heroism. Samavaye tato radnyam समवायेततो राज्ञाम् कन्यां भर्तु स्वयंवरान्. कन्यां भर्तु स्वयंवराम् प्राप्तवान् अर्जुनः कृष्णाम् प्राप्तवानर्जुनः कृष्णाम्
कृत्वा कर्मसु दुष्करम् कृत्वा कर्मसु दुष्करम् समवाये ततो राज्ञाम् कन्याम् भर्तु स्वयंवराम् प्राप्तवान् अर्जुनः कृष्णाम् कृत्वा कर्मसु दुष्करम् गुड् समवाये ततो राज्ञां कन्यां भर्तु स्वयंवरां प्राप्तवान् अर्जुनः कृष्णां कृत्वा कर्मसु दुष्करम्. A few years after, Arjuna, after performing a difficult feat of archery, obtained the hands of Draupadi at the Swayamvara in the midst of a great assemblage of kings and princes. Tatah prabhriti lokesmin ततः प्रभृति लोकेऽस्मिन् पूज्य सर्वधनुष्मताम् पूज्यः सर्वधनुष्मताम् आदित्य इव दुष्प्रेक्ष्यः आदित्य इव दुष्प्रेक्ष्यः समरेष्वपि चाभवत्. समरेष्वपि चाभवत् ततः प्रभृति लोकेऽस्मिन् पूज्यः सर्वधनुष्मताम् आदित्य इव दुष्प्रेक्ष्यः समरेष्वपि चाभवत्. Very good. ततः प्रभृति लोकेऽस्मिन् पूज्य सर्वधनुष्मताम् आदित्य इव दुष्प्रेक्ष्यः समरेष्वपि चाभवत्. From that day, he was very much respected by all men as a great bowman. Like the sun, he appeared in the field of battle and was difficult to be beheld by enemies. Sa sarvan parthivan jitva. सर्वान् पार्थिवान् जित्वा पार्थीस्थ महाप्राण सर्वान् पार्थिवान् जित्वा सर्वांश्च महतो गणान् सर्वांश्च महतो गणान् आजहारार्जुनो राज्ञः आजहारार्जुनो राज्ञः राजसूयं महाक्रतुम्. राजसूयं महाक्रतुम् स सर्वान् पार्थिवान् जित्वा सर्वांश्च महदो गणान् आजहारार्जुनो राज्ञः राजसूयं महाक्रतुम्. Very good. स सर्वान् पार्थिवान् जित्वा सर्वांश्च महतो गणान् आजहारार्जुनो राज्ञः राजसूयं महाक्रतुम्. He defeated all the neighboring potentates and chief tribes and thus accomplished all that was necessary for the king Yudhishthira to perform the great Rajasuya sacrifice. Annavan Dakshinavanscha. अन्नवान् दक्षिणावांश्च सर्वैः समुदितो गुणैः सर्वैः समुदितो गुणैः युधिष्ठिरेण सम्प्राप्तो राजसूयो महाक्रतुः. युधिष्ठिरेण सम्प्राप्तो राजसूयो महाक्रतुः सूनयाद्वासुदेवस्य. Su is a short. सुनयाद्वासुदेवस्य सुनयाद्वासुदेवस्य भीमार्जुनबलेन च भीमार्जुनबलेन च घातयित्वा जरासन्धम् घातयित्वा जरासन्धम् चैद्यं च बलगर्वितम्. चैद्यं च बलगर्वितम् अन्नवान् दक्षिणवांश्च सर्वैः समुदितो गुणैः युधिष्ठिरेण सम्प्राप्तो राजसूयो महाक्रतुः सुनयाद्वासुदेवस्य
अर्जुन बलेन च दादयित्वा जरासन्धम् घातयित्वा खादयित्वा जरासन्धम् चैद्यं च बलगर्वितम् गुड् अन्नवान् दक्षिणावांश्च सर्वैः समुदितो गुणैः युधिष्ठिरेण सम्प्राप्तो राजसूयो महाक्रतुः सुनयाद् वासुदेवस्य भीमार्जुनबलेन च घातयित्वा जरासन्धम् चैद्यं च बलगर्वितम्. After killing Jarasandha, proud of his prowess through the wise counsel of Krishna and by the prowess of Bhima and Arjuna, Yudhishthira acquired the right to perform the Rajasuya, which was abounded in provisions and offerings and was full of transcendent merits. Duryodhanam samagachat. The ending. दुर्योधनं समागच्छत् अर्हणानि ततस्ततः अर्हणानि ततस्ततः मणिकाञ्चनरत्नानि मणिकाञ्चनरत्नानि गोहस्त्यश्वधनानि च गोहस्त्यश्च धनानि च गोहस्त्यश्वधनानि च करेक्ट विचित्राणि च वासांसि विचित्राणि च वासांसि प्रावारावरणानि च प्रावारावरणानि च कम्बलाजिनरत्नानि कम्बलाजिनरत्नानि राङ्कवास्तरणानि च राङ्गवास्तरणानि च समृद्धान्तान् तथा दृष्ट्वा समृद्धान्तान् तथा दृष्ट्वा पाण्डवानां तदाश्रियम् ईर्ष्या समुत्थः सुमहान् न एण्डिङ्ग् ईर्ष्या समुत्थः सुमहान् तस्य मन्युरजायत तस्य मन्युरजायत दुर्योधनं समागच्छत् त एण्डिङ्ग् स्टार्टिङ्ग् अर्हणानि दुर्योधनं समागच्छत् अर्हणानि ततस्ततः मणिकाञ्चनरत्नानि गोहस्तश्वधनानि च गोहस्त्यश्वधनानि च विचित्राणि च वासांसि प्रावरावरणानि च प्रावरावरणानि This va here, dirgha. Yeah, dirgha only. So you are saying prava, so it should be prava. Prava. Yeah, pravaravarani cha. Yeah. Kambalajina Reknani Shankavas Rangavastaranani cha Samradhantam tatha drishtva Pandavanan tada shriyam Irshya samuktas sumahan tasya manyurajayata दुर्योधनं समागच्छत् अर्हणानि ततस्ततः
मणिकाञ्चनरत्नानि गोहस्त्यश्वधनानि च विचित्राणि च वासांसि प्रावारावरणानि च कम्बलाजिनरत्नानि राङ्कवास्तरणानि च समृद्धान्तान् तथा दृष्ट्वा पाण्डवानां तदा श्रियम् ईर्ष्यासमुत्थः सुमहान् तस्य मन्युरजायत. Duryodhana came to this sacrifice when he saw all sides the great wealth of Pandavas, the offerings, the precious stones, gold and jewels, elephants and horses, valuable textures, garments and mantles, shawls and furs, carpets made of the skin of the Ranku. He was filled with envy and became very angry. Vimana pratiman tatra विमानप्रतिमान् तत्र मयेन सुकृतां सभाम् मयेन सुकृतां सभाम् पाण्डवानामुपहताम् पाण्डवानामुपहृताम् स दृष्ट्वा पर्यतप्यत. स दृष्ट्वा पर्यतप्यत विमानप्रतिमान् तत्र मयेन सुकृतां सभां पाण्डवानामुपहृतां स दृष्ट्वा पर्यतप्यत. Very good. Thank you, Radhakrishnan ji. विमानप्रतिमान् तत्र मयेन सुकृतां सभां पाण्डवानामुपहतां स दृष्ट्वा पर्यतप्यत. When he saw the hall of assembly beautifully constructed by Maya after the celestial court, he became exceedingly sorry. Sajid ji. The last 10 shlokas now for today. तत्रावहसितश्चासीत् तत्रावहसितश्चासि प्रस्कन्दनिव सम्भ्रमात् प्रस्कन्दनिव सम्भ्रमात् प्रत्यक्षं वासुदेवस्य प्रत्यक्षं वासुदेवस्य भीमेनानभिजातवत् भीमेनानभिजातवत् तत्रावहसितश्चासीत् प्रस्कन्दनिव सम्भ्रमात् प्रत्यक्षं वासुदेवस्य भीमेनानभिजातवत्. Good. तत्रावहसितश्चासीत् प्रस्कन्दन्निव सम्भ्रमात् प्रत्यक्षं वासुदेवस्य भीमेनानभिजातवत्. To charging him more when he was confused at certain architectural deceptions, Bhima sneered at him before Vasudeva, saying he was of low birth. Sabhogan vividhan bhunjan सभोगान् विविधान् भुञ्जन् ratnani vividhani cha रत्नानि विविधानि च kathito dhritarashtrasya कथितो धृतराष्ट्रस्य महाप्राण तल्प प्राण धृत कथितो धृतराष्ट्रस्य विवर्णो हरिणः कृशः विवर्णो हरिणकृशः सभोगान् विविधान् भुञ्जन् रत्नानि विविधानि च कथितो धृतराष्ट्रस्य विवर्णो हरिणकृशः. Good. Sabhogan vividhan bhunjan ratnani vividhani cha kathito dhritarashtrasya vivarno harinah krishaha. It was represented to Dhritarashtra that his son, notwithstanding he was partaking various objects of enjoyments and valuable things, was becoming pale, lean and meager. Anvajanat tato dyutam अन्वजानात् ततो द्यूतम् द्यूतम प्रपाद एंडिंग अन्वजानात् ततो द्यूतम्
धृतराष्ट्रसुतप्रियः धृतराष्ट्रसुतप्रियः तच्छ्रुत्वा वासुदेवस्य तच्छ्रुत्वा वासुदेवस्य कोपः कोपः समभवन्महान् अन्वजानात् ततो द्यूतं धृतराष्ट्रसुतप्रियः तच्छ्रुत्वा वासुदेवस्य कोपः समभवन्महान् गुड अन्वजानात् ततो द्यूतं धृतराष्ट्रसुतप्रियः तच्छ्रुत्वा वासुदेवस्य कोपः समभवन्महान्. Out of affection for him, the blind king gave his son permission to play at dice with the Pandavas. When Krishna came to know this, he became very angry. Nati Preetamanaschasit, the ending. नातिप्रीतमनाश्चासीत्. Nati is not there. Hasva with the Dvitva. Nati Preeta नातिप्रीतमनाश्चासीत्. Asit, the ending. Vivadaംश्चान्वमोदत विवादांश्चान्वमोदत द्यूतादीननयान् घोरान् द्यूतादीनयान् घोरान् द्यूतादीननयान् घोरान् द्यूतादीननयान् घोरान् द्यूतादीनयान् घोरान् विविधांश्चाप्युपैक्षत विविधांश्चाप्युपैक्षत नातिप्रीतमनाश्चासीत् विवधांश्चान्वमोदतः मोदत द्यूतादीनयान् घोरान् विविधांश्चाप्युपैक्षत. Correct. नातिप्रीतमनाश्चासीत् विवादांश्चान्वमोदत द्यूतादीननयान् घोरान् विविधांश्चाप्युपैक्षत. And being displeased, he did nothing to stop the dispute, but overlooked the fatal game and other horrible unjust deeds that were the result of it. Nirasya viduram bhishmam निरस्य विदुरं भीष्मम् द्रोणं शारद्वतं कृपम् द्रोणं शारदद्वतं कृपम् द्रोणं शारद्वतं कृपम् द्रोणं शारद्वतं कृपम् र will be with द्रोणं शारद्वतं कृपम् द्रोणं शारद्वतं कृपम् विग्रहे तु मूले तस्मिन् विग्रहे तु मले तस्मिन् दहन् क्षत्रं परस्परम् दहन् क्षत्रं परस्परम् निरस्य विदुरं भीष्मं द्रोणं शारद्वतं कृपम् विग्रहे तु मूले तस्मिन् दहन् क्षत्रं परस्परम्. Good. निरस्य विदुरं भीष्मं द्रोणं शारद्वतं कृपम् विग्रहे तु मूले तस्मिन् दहन् क्षत्रं परस्परम्. In spite of Bhishma, Drona, Vidura, and the son of Sharadvata, Kripa, he made the Kshatriyas kill one another in the great battle that followed. Jayatsu Panduputreshu जयत्सु पाण्डुपुत्रेषु श्रुत्वा सुमहदप्रियम् श्रुत्वा सुमहदप्रियम् दुर्योधनमतं ज्ञात्वा दुर्योधनमतज्ञात्वा कर्णस्य शकुनेस्तथा कर्णस्य शकुनेस्तथा धृतराष्ट्रश्चिरं ध्यात्वा धृतराष्ट्रस्थिरं ध्यात्वा चिरं ध्यात्वा धृतराष्ट्रश्चिरं ध्यात्वा सञ्जयं वाक्यमब्रवीत् सञ्जयं वाक्यमब्रवीत् शृणु सञ्जय सर्वं मे शृणु सञ्जय सर्वं मे न चासूयितुमर्हसि न चासूयितुमर्हसि
धृतराष्ट्रच्छिरं Jayatsu Pandu. Jayatsu Pandu. जयत्सु पाण्डुपुत्रेषु श्रुत्वा सुमहदप्रियं दुर्योधनमतज्ञात्वा कर्णस्य शकुनेस्तथा धृतराष्ट्रश्चिरं ध्यात्वा सञ्जयं वाक्यमब्रवीत् शृणु सञ्जय सर्वं मे न चासूयितुमर्हसि. Good. Jayatsu Panduputreshu Shrutva Sumahadapriyam Duryodhanamatanhyatva Karnasya Shakunestatha Dhritarashtrashchirandhyatva Sanjayam Vakyam Abravit Shrunu Sanjaya Sarvam Me Nachasuitumarhasi. At the end of the battle, Dhritarashtra, hearing the news of the Pandavas' success, and recollecting the vows that Duryodhana, Karna, and Shakuni had taken, thought for a while and addressed Sanjaya thus: Listen to me, O Sanjaya. Listen to all I am now about to say. You will then find it is not fit to treat me with contempt. Shrutavanasi medhavi. श्रुतवानसि मेधावी Buddhiman pradnya sammataha. बुद्धिमान् प्राज्ञसम्मतः Na vigrahe mama matihi. न विग्रहे मम मतिः न च प्रिये कुलक्षये. न च प्रिये कुलक्षये. श्रुतवानसि मेधावी बुद्धिमान् प्राज्ञसम्मतः न विग्रहे मम मतिः न च प्रिये कुलक्षये. न च प्रिये. न च प्रिये कुलक्षये. श्रुतवानसि मेधावी बुद्धिमान् प्राज्ञसम्मतः न विग्रहे मम मतिः न च प्रिये कुलक्षये. You are learned in Shastras, you are intelligent, and you are possessed of wisdom. Here, my inclinations were never for war, nor did I feel pleasure in the destruction of my race. न मे विशेषः पुत्रेषु. न मे विशेषः पुत्रेषु. स्वेषु पाण्डुसुतेषु वा. स्वेषु पाण्डुसुतेषु वा. वृद्धमामभ्यसूयन्ति. वृद्धमामभ्यसूयन्ति. पुत्रा मन्युपरायणाः. पुत्रा मन्युपरायणाः. अहं त्वचक्षुः कार्पण्यात्. अहं त्वचक्षुः कार्पण्यात्. पुत्रप्रीत्या सहामि तत्. पुत्रप्रीत्या सहामि तत्. मुह्यन्तं चानुमुह्यामि. मुह्यन्तं चानुमुह्यामि. दुर्योधनमचेतनम्. दुर्योधनमचेतनम्. न मे विशेषः पुत्रेषु स्वेषु पाण्डुसुतेषु वा. वृद्धमामभ्यसूयन्ति पुत्रा मन्युपरायणाः. अहं त्वचक्षुः कार्पण्यात् पुत्रप्रीत्या सहामि तत्. मुह्यन्तं चानुमुह्यामि दुर्योधनमचेतनम्. न मे विशेषः पुत्रेषु स्वेषु पाण्डुसुतेषु वा. वृद्धमामभ्यसूयन्ति पुत्रा मन्युपरायणाः. अहं त्वचक्षुः कार्पण्यात् पुत्रप्रीत्या सहामि तत्. मुह्यन्तं चानुमुह्यामि दुर्योधनमचेतनम्. I felt no difference between my sons and the sons of Pandu. As if suddenly Dhritarashtra, some wisdom has gone. My own sons were wayward and they hated me because I was old and blind. I bore all on account of my miserable state of being blind and for paternal affection. I was foolish and thoughtless. Duryodhana grew in folly. Rajasuye Shriyam Drishtva. राजसूये श्रियं दृष्ट्वा पाण्डवस्य महौजसः. पाण्डवस्य महौजसः.
तच्चावहसनं प्राप्य तच्चावहसनं प्राप्य सभारोहणदर्शने सभारोहणदर्शने दर्शने राजसूय न not ने न सभारोहणदर्शने राजसूये श्रियं दृष्ट्वा पाण्डवस्य महौजसः तच्चावहसनं प्राप्य सभारोहणदर्शने राजसूये श्रियं दृष्ट्वा पाण्डवस्य महौजसः तच्चावहसनं प्राप्य सभारोहणदर्शने My own son was a spectator. My own son was a spectator of the great wealth of the powerful sons of Pandu and was sneered at for his awkwardness in entering into the hall. Amarshana swayam jetum. अमर्षणं स्वयं जेतुम् Amarshana swayam. Not anuswara visarga. अमर्षणः स्वयं जेतुम् Correct. Ashaktah pandavan rane. अशक्तः पाण्डवान् रणे Nirutsahascha sampraptum. निरुत्साहश्च सम्प्राप्तुम् Sushriyang kshatriyopi san. सुश्रियन् क्षत्रियोऽपि सन् गान्धारराजसहितः गान्धारराजसहितः छद्मद्यूतममन्त्रयत् what is छद्म and then that is a dvitva छद्मद्यूतम mantrayat. So छद्मद्यूतम amantrayat. छद्मद्यूतममन्त्रयत् तत्र यद्यद्यथा ज्ञातम् तत्र यद्यथा ज्ञातम् Okay, say it like this. Tatra yad yatha. Tatra yadyatha jnatam. तत्र यद्यथा ज्ञातम् Tatra yad yatha. Yad 2 times you say. तत्र यद्यथा ज्ञातम् Correct. Maya sanjaya tachrunu. मया सञ्जय तच्छृणु Shrutva tu mama vakyani. श्रुत्वा तु मम वाक्यानि Buddhiyuktani tatvataha. बुद्धियुक्तानि तत्त्वतः Tato jnāsyasi maಂ saute. ततो न्यास्यसि मांसौ ते प्रज्ञाचक्षुषमित्युत प्रज्ञाचक्षुषमित्युत अमर्षणः स्वयं जेतुम् अशक्तः पाण्डवान् रणे निरुत्साहश्च सम्प्राप्तुम् सुश्रियं क्षत्रियोऽपि सन् गान्धारराजसहितः छद्मद्यूतममन्त्रयत् तत्र यद्यथा ज्ञातम् मया सञ्जय तच्छृणु श्रुत्वा तु मम वाक्यानि बुद्धियुक्तानि तत्त्वतः ततो न्यास्यसि मांसौ ते चक्षुषमित्युत. Very good. Thank you, Sajay ji. Amarshana swayam chetum ashaktah pandavan rane nirutsahascha sampraptum sushriyam kshatriyopi san gandhara raja sahitaha छद्मद्यूतममन्त्रयत् तत्र यद्यद्यथा ज्ञातम् मया सञ्जय तच्छृणु श्रुत्वा तु मम वाक्यानि बुद्धियुक्तानि तत्त्वतः ततो ज्ञास्यसि मांसौ ते प्रज्ञाचक्षुषमित्युत. Being unwilling to bear all this at the same time,
being incapable of vanquishing the Pandavas in the field of battle, he planned a most unjust game at dice. Instead of being willing to obtain fortune by his own exertion and with the help of the king of Gandhara, here, O Sanjaya, all that happened afterwards and all that came to my knowledge, when you hear all that I say, recollecting everything, you will then know me to be a man of having prophetic eyes. So with His grace, we have completed today actually 43 verses, which is very good. So from 30 verses, we have slowly graduated, and slowly once we start getting the hook of it, we will complete probably 50 verses. So from past few weeks, each classes are from a different location. First from Kerala, then from Kolvan, today in Pune. Next Sunday it will be in Bombay, and the following Sunday from Ayodhya. So Ayodhya's camp is in such a way that I think the 2 o'clock, the lunchtime, I should be able to take the class. So from Ayodhya, hopefully we pray at Ramji's feet that he should not take our class away from us. This is the only class that's happening at the moment. So not tomorrow's Monday, the following Monday onwards, I'll be in Ayodhya till about 12. Then I'll return to Kerala. But there is a Bhagavad Saptaha over there, which is just 200 meters away from my house in Vishnu temple. And we consider that as our temple. So soon after Bhagavad Saptaha, we should be able to conduct all our classes, hoping that no other camp attracts me so that the classes get a continuity. Okay. Yes, Anish, you have a question. In 145, there's Sushriyam and Kshatriyo. What will that Anuswara be? 141. 145. Nirutsahascha sampraptum sushriyam kshatriyopi va. No, because it will be like ka. So ksha is a ka and a sh together. So anuswara before a ksha will be like in the ka vargas, n, like in Ganga. Sushriyam kshatriyopi san. Yeah. Okay, fine. Okay. Anybody else with any other doubts? Okay, so let's stop this for today, and then next week we continue from 147, and then I'll be in Bombay at that time. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Krishnarpanamastu. Hari Om, everyone. Thank you for Hari joining. Om, Auntie. Hari Om. Hari Om, my dear Thank child. Hari you. Om. Thank you, Varshaji. Hari Om. Thank you, Hari Varshaji. Om. Thank you. Thank Thank you. you. Have a safe trip and a good darshan at Ayodhya. Thank you. And I'll hold all of you in my I got prayers. Thank you. Hari Om, Varshaji. Thank Oh, you. yay, Heike, I see you got your books in Germany. Yeah, my God. Amazing. Now I can Awesome. follow. Yes. Amazing. Great going. I hope everybody is getting their copies ordered and Of have it. it. Yes, and it's something very good to have and have it at home, because the scriptures, they are the gods themselves in another form. So we should have our scriptures. Thank you. Hari Om. Thank you. Hari Om. Thank you. Namaste ji. Namaste ji. Hari Om.